जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद् यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रम्।